श्री गणेश वंदना। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। प्रातस्मरणम्। कराग्रे वसते लक्ष्मीः करमध्ये सरस्वती करमूले तु गोविन्दः प्रभाते करदर्शनम् समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे। ब्रह्मा मुरारी त्रिपुरान्तकारी भानुश्च श्रीभूमिसुता बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनौ प्यासुरिपिङ्गलौ च सप्ताश्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाश्चलाश्च सप्तर्षयोदीपवनानि सप्त भूराधिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। पृथ्वी सगन्धा सरसास्ततापः स्पर्शिश्च वायुज्वलनं च तेजः नभश्च शब्दं महता सहेव कुर्वन्तु सर्वे मम सुप्रभातम्। प्रातः स्मरणमेतद्यो विदित्वा तरता पठेत् सः सम्यक् धर्मनिष्ठा स्यात् संस्मृता खण्डभारतः। भारत माता की जय। एकात्मता स्तोत्रम्। ॐ सच्चिदानन्दरूपाय नमोस्तु परमात्मने ज्योतिर्मय स्वरूपाय विश्वमाङ्गल्यमूर्तये प्रकृतिः पञ्चभूतानि ग्रहालोकाश्वरास्तथा दिशः कालश्च सर्वेषां सदा कुर्वन्तु मङ्गलम्। रत्नाकराधौतपदां हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरम्। महेन्द्रो मलयः सह्यो देवतात्मा हिमालयः ध्येयो रैवतको विन्ध्यो गिरिश्चरावलिस्तथा गंगा सरस्वती सिन्धुर्ब्रह्मपुत्रश्च गण्डकी कावेरी जमुना रेवा कृष्णा गोदा महानदी अयोध्या मथुरा माया काशी कांची अवंतिका वैशाली द्वारिका धेया पुरी तक्षशिला गया प्रयाग पाटलिपुत्रं विजयानगरं महत् इंद्रप्रस्थं सोमनाथः तथामृतः सरप्रियम्। चतुर्वेदाः पुराणानि सर्वोपनिषदस्तथा रामायणं भारतं च गीता षड्दर्शनानि च जैनागमास्त्रिपिटका गुरुग्रन्थः शताङ्गिरः
एषः ज्ञाननिधि श्रेष्ठः श्रद्धेयो ऋति सर्वदा अरुन्धत्यानुसया च सावित्री जानकी सती द्रौपदी कन्नगी गार्गी मीरा दुर्गावती तथा लक्ष्मीरहल्या चन्नमा रुद्रमाम्बा सुविक्रमा निवेदिता शारदा च प्रणम्य मातृदेवताः श्रीरामो भरतः कृष्णो भीष्मो धर्मस्तथार्जुनः मार्कण्डेयो हरिश्चन्द्रः प्रह्लादो नारदो ध्रुवः हनुमान् जनको व्यासो वसिष्ठश्च शुको बलिः दधीचि विश्वकर्माणो पृथु वाल्मीकि भार्गवाः भगीरथश्चकलव्यो मनुधन्वन्तरिस्तथा शिबिश्चरन्ति देवश्च पुराणो गीतकीर्तयः बुद्धजिनेन्द्रगोरक्ष्य पाणिनिश्च पतञ्जलिः शङ्करो मध्यनिमार्कौ श्रीरामानुजवल्लभौ झूलेलालोऽथ चैतन्य तिरुवल्लुवरस्तथा नायन्मारालबारश्च कम्बश्च वसवेश्वरः देवोलो रविदासश्च कबीरो गुरुनानकः नरसिंहतुलसीदासो दशमेशो दृढव्रतः श्रीमत्शङ्करदेवश्च बन्धु सायणमाधवौ ज्ञानेश्वरस्तुकारामो रामदासः पुरन्दरः बिरसा सहजानन्दो रामानन्दस्तथा महान् वितरन्तु सदैवैते दैवीं सद्गुणसम्पदम् भरतर्षिः कालिदासः श्रीभोजजकणस्तथा सूरदासस्त्यागराजो रसखानश्च सत्कविः रविवर्मा भातखण्डे भाग्यश्चन्द्रः स भूपतिः कलावन्तश्च विख्यातः स्मरणीया निरन्तरम् अगस्त्याकम्बुकौण्डिन्यो राजेन्द्रश्चोलवंशजः अशोकः पुष्यमित्रश्च खारवेलसुनीतिमान् चाणक्यचन्द्रगुप्तौ च विक्रमः शालिवाहनः समुद्रगुप्तः श्रीहर्षः शैलेन्द्रो वप्परावलः लाचित् भास्करवर्मा च यशोधर्मा च हुणजित् श्रीकृष्णदेवरायश्च ललितादित्य उद्बलः मुसुनुरीनायकौ तौ प्रतापः शिवभूपतिः रणजितसिंह इत्येते वीरा विख्यातविक्रमाः वैज्ञानिकश्च कपिलः कणादः सुश्रुतस्तथा चरको भास्कराचार्यो वराहमिहिरसुधीत् नागार्जुन भरद्वाज आर्यभट्टो वसुर्बुधः ध्येयो वेङ्कटरामश्च विज्ञारामानुजोदयः रामकृष्णो दयानन्दो रवीन्द्रो राममोहनः
रामतीर्थोरविन्दश्च विवेकानन्द उद्देशाः दादाभाई गोपबन्धु तिलक गान्धिरादृताः रमण मालवीयश्च श्रीसुब्रह्मण्यभारती सुभाषः प्रणवानन्दः क्रान्तिवीरो विनायकः ठक्करो भीमरावश्च फुले नारायण गुरुः संघशक्ति प्रणेतारौ केशव माधवस्तथा स्मरणीया सदैवैते नवचैतन्यदायकाः अनुक्ता ये भक्ताः प्रभुचरणसंसक्तहृदयाः अनिर्धिष्ठवीरा अधिसम्रमुद्धस्तरिपवः समाजोद्धर्तारः सुहितकरविज्ञाननिपुणाः नमस्तेभ्यो भूयात् सकलसृजनेभ्यः प्रतिदिनम् इदम् एकात्मता स्तोत्रं श्रद्धेया यशदा पठेत् स राष्ट्रधर्मनिष्ठावान् अखण्डं भारतं स्मरेत्। भारत माता की जय। एकात्मता मंत्रम यं वेदिका मंत्रदृशः पुराणा इंद्रं अजमं मतरीश्वानमाहुः वेदान्तिनो निर्वचनीयमेकं यं ब्रह्म शब्दैर्न विनिर्दिशन्ति सैवायमीशं शिव इत्यवोचन् यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धस्तथा हर्निति बौद्धजैनः सत्श्रीयकालेति कश्चित्कसन्तः शास्तेति केचिति प्रकृतिकुमारः स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारं स एक एव प्रभुरद्वितीयः।